नमस्ते इवन अध्यायदूरु श्लोकः अथ तृतीयोऽध्यायः कर्मयोगः वाच उवाच ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत् कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् इन अथ तृतीयोऽध्यायः कर्मयोगः अर्जुनो वाच ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चित्य येन श्रेयोहमाप्नुयाम श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच ज्यायसि कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि वे तदेकं वद निश्चित्य येन श्रीभगवानुवाच ಲೋಕೇಸ್ವಿನ್ ವಿಧಾ ನಿಷ್ಠಾ ಪುರಾ ಪ್ರೋಕ್ತ ಜ್ಞಾನ ಯೋಗೇನ ಸಾಂಖ್ಯಾಂ ಕರ್ಮಯೋಗೇನ ಯೋಗಿ ನವತ್ತಿಗೆ ಮೂರನೇ ಅಧ್ಯಾಯದ ಮೂರು ಶ್ಲೋಕಗಳು ಆದವು ಮುಂದುವರಿದ ಶ್ಲೋಕಗಳೊಂದಿಗೆ ಮತ್ತೆ ಬರ್ತೇನೆ ಧನ್ಯವಾದಗಳು